జై శ్రీకృష్ణ అండి. నా పేరు రాజకుమారి నండూరి. మేము హైదరాబాద్‌లో ఉంటున్నాము. ఆహ్, నేను గీతా పరివార్ ఒలింపియాడ్ ద్వారా ఇప్పుడు పద్య పఠనంలో 13వ అధ్యాయం చదువుతున్నాను భగవద్గీతలో. జై శ్రీకృష్ణ. ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్భగవద్గీతా అథ त्रयोदशोऽध्यायः. श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुर्क्षेत्रम् इति त्वदितः। क्षेत्रं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानै यत्तज्ज्ञानं मतं मम। तत्क्षेत्रं यच्च यदृश्च यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतैः छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकंश पञ्चचेन्द्रियगोचराः। इच्छा द्वेषः सुखं दुःखं संशत्ताच्चेतना धृति। एतत्क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्बिध्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यमहङ्कार एव च जन्ममृत्युजराव्याधि दुःखदोषानुदर्शनम्। आसक्तिरनभिष्वज्ञः पुत्रदार गृहादिषु नित्यं च समचित्त्वम् इष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वमरतिर्जनसंसदि। अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानाददर्शनम्। एतज्ज्ञात्वामिति प्रोक्तम् अज्ञानै यदतोऽन्यदा। ज्ञेयं यत् प्रवक्ष्यामि यज्ञात्वा अमृतमश्नुते। अनादिमत्परब्रह्म न सत्तन्नासदुच्यते। सर्वतः पाणिपदं तत्सर्वतोक्षिशोरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृश्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानामाचरं चरमेव च सूक्ष्मात्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते। ज्ञानैर्ज्ञानगम्यं हृदि सर्वस्य विशिष्टितम् इति क्षेत्रं तथा ज्ञानैर्ज्ञोक्तं समासतः। मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विद्यन्नादि उभावपि विकाराश्च गुणाश्चैव विद्धि प्रकृतिसम्भवान्। कार्याकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतिस्थो हि भुज्वे प्रकृतिजाज्ञुनान्। कारणं गुणसङ्ख्योऽस्य सदस विद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः।
परमात्मेति चाप्युक्तो देहिस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वमे मजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातिरनन्तैव मृत्युं श्रुतिपरायणाः यावत् सञ्चायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठं परमेश्वरम् विनश्यत्स विनश्यस्तं यः पश्यति समं पश्यन्सि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति पराङ्गतिं प्रकृतिश्चैव च कर्माणि क्रियायामानि सर्वशः यशः पश्यति तदात्मानं मक्षराक्तं न पश्यति यथा भूतपृथग्भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्भवदुच्यते तथा अनादित्वान्निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्माद् आकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नत्यं लोकमिमं रविः क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवाम् अन्तरं ज्ञानचक्षुषा भूतः प्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।